ॐ नमो भगवते वासुदेवाय। श्रीशुक उवाच अथ तमुत्पत्त्यैवाभिव्यज्यमानभगवल्लक्षणम् साम्योपशमवैराग्यैश्वर्यमहाविभूतिभिरनुदिनमेधमानानुभावम् प्रकृतयः प्रजा ब्राह्मणा देवताश्चावनितलसमवनायातितराञ्जगृधुः तस्य हवा इत्थं वर्ष्मणा वरीयसा बृहच्छ्लोकेन चौजसा बलेन श्रिया यशसा वीर्यशौर्याभ्याञ्च पिता ऋषभ इतीदन्नाम चकार। तस्य हीन्द्रस्पर्धमानो भगवान् वर्षेण ववर्ष तदवधार्य भगवान् ऋषभदेवो योगेश्वरप्रहस्यात्मयोगमायया स्ववर्षमजनाभन्नामाभ्यवर्षते नाभिस्तु यथाभिलषितम् सुप्रजस्त्वमवरुध्यातिप्रमोदभरविह्वलो गद्गदाक्षरया गिरास्वैरं गृहीतनरलोकसधर्मं भगवन्तं पुराणपुरुषम् मायाविलसितमतिर्वत्सता तेति सानुरागमुपलालयन् परां निर्वृतिमुपगतः विदितानुरागमापौरप्रकृतिजनपदो राजानाभिरात्मजम् समयसेतुरक्षायामभिषिच्य ब्राह्मणेषूपनिधाय सह मेरुदेव्या विशालायां प्रसन्ननिपुणेन तपसा समाधियोगेन नरनारायणाख्यं भगवन्तं वासुदेवमुपासीनः कालेन तन्महिमानमवाप। यस्य पाण्डवेयः श्लोकावुदाहरन्ति को नु तत्कर्म राजर्षेर्नाभेरन्वाचरेत् पुमान् अपत्यतामगाद्यस्य हरिशुद्धेन कर्मणा ब्रह्मण्योऽन्यः कुतो नाभेर्विप्रामङ्गलपूजिताः यस्य बर्हिषि यज्ञेशं दर्शयामासुरोजसा। अथः भगवान् ऋषभदेवः स्ववर्षं कर्मक्षेत्रमनुमन्यमानः प्रदर्शितगुरुकुलवासो लब्धवरैर्गुरुभिरनुज्ञातो गृहमेधिनां धर्माननुशिक्षमाणो जयन्त्यामिन्द्रदत्तायामुभयलक्षणम् कर्मसमाम्नायां नातमभियुञ्जन्नात्मजानामात्मसमानानां शतं जनयामास। येषां खलु महायोगी भरतो ज्येष्ठश्रेष्ठगुण आसीद्येनेदं वर्षं भारतमिति व्यपदिशन्ति। तमनुकुशावर्त इलावर्तो ब्रह्मावर्तो मलयः केतुर्भद्रसेन इन्द्रस्पृग्विदर्भः कीकट इति नवनवतिप्रधानाः कविर्हरिरन्तरिक्षप्रबुद्धः पिप्पलायनः आविर्होत्रोधद्रुमिलश्चमसः करभाजनः इति भागवतधर्मदर्शना नवमहाभागवतास्तेषां सुचरितम् भगवन्महिमोपबृंहितं वसुदेवनारदसंवादमुपशमायनमुपरिष्टाद्वर्णयिष्यामः। यवीयां स एकाशीतिर्जायन्ते याः पितुरादेशकरा महाशालीना महाश्रोत्रिया यज्ञशीलाः कर्मविशुद्धा ब्राह्मणा बभूवुः। भगवान् ऋषभसंज्ञ आत्मतन्त्रस्वजन्नित्यनिवृत्तानर्थपरम्परः केवलानन्दानुभव ईश्वर एव विपरीतवत्कर्माण्यारभमाणः कालेनानुगतं धर्ममाचरणेनोपशिक्षयन्न तद्विदां सम उपशान्तो मैत्रः कारुणिको धर्मार्थयशः प्रजानन्दामृतावरोधेन
गृहेषु लोकं नियमयत् यद्यच्छीर्षण्याचरितं तत्तदनुवर्तते लोकः यद्यपि स्वविदितं सकलधर्मं ब्राह्मं गुह्यं ब्राह्मणैर्दर्शितमार्गेण सामादिभिरुपायैर्जनतामनुशशासा द्रव्यदेशकालवयश्रद्धर्त्विग्विविधोद्देशोपचितैः सर्वैरपि क्रतुभिर्यथोपदेशं शतकृत्व इयाज भगवतर्षभेण परिरक्ष्यमाण एतस्मिन् वर्षे न कश्चन पुरुषो वाञ्छन्त्यविद्यमानमिवात्मनोऽन्यस्मात् कथञ्चन किमपि कर्हिचिदवेक्षते भर्तर्यनुसवनं विजृम्भितस्नेहातिशयमन्तरेण स कदाचिदटमानो भगवान् ऋषभो ब्रह्मावर्तगतो ब्रह्मर्षिप्रवरसभायां प्रजानां निशामयन्तीनामात्मजानवहितात्मनः प्रस्रजप्रणयभरसुयन्त्रितानप्युपशिक्षयन्निति होवाच। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे चतुर्थोऽध्यायः। सर्वत्र गोविन्दनामसङ्कीर्तनम्। गोविन्द गोविन्द।